अथ 47 सर्गः। रावणेन तु वैदेही तदा पृष्टा जिहीर्षुणा परिव्राजकरूपेण शशंसात्मानमात्मना ब्राह्मणश्चातिथिश्चैष अलुप्तो हि शपेतमाम् इति ध्यात्वा मुहूर्तम् तु सीतावचनमब्रवीत् दुहिता जनकस्याहम् मैथिलस्य महात्मनः सीता नाम्नास्मि भद्रम् ते रामस्य महिषी प्रिया उषित्वा 12 समा इक्ष्वाकूणान् निवेशने भुञ्जानामानुषान् भोगान् सर्वकामसमृद्धिनी तत्र 13 वर्षे राजा मन्त्रयत प्रभुः अभिषेचयितुम् रामम् समेतो राजमन्त्रिभिः तस्मिन् सम्भ्रियमाणे तु राघवस्याभिषेचने कैकेयी नाम भर्तारम् ममार्यायाचते वरम् परिगृह्यतु कैकेयी श्वशुरम् सुकृतेन मे मम प्रव्राजनम् भर्तुर्भरतस्याभिषेचनम् द्वावयाचत भर्तारम् सत्यसन्धम् नृपोत्तमम् नाद्य भोक्ष्येन च स्वप्स्येन पास्येन कदाचन एष मे जीवितस्यान्तो रामो यदभिषिच्यते इति ब्रुवाणाम् कैकेयीम् श्वशुरो मे सपार्थिवः अयाचतार्थैरन्वर्थैर्न च याच्न्याम् चकारसा मम भर्ता महातेजा वयसा 25 18 हि वर्षाणि मम जन्मनि गण्यते रामेति प्रथितो लोके सत्यवाञ्छीलवाञ्छुचिः विशालाक्षो महाबाहुः सर्वभूतहिते रतः कामार्तश्च महाराजः पिता दशरथः स्वयम् कैकेय्याः प्रियकामार्थम् तम् रामम् नाभ्यषेचयत् अभिषेकाय तु पितुः समीपम् राममागतम् कैकेयी मम भर्तारमित्युवाच द्रुतम् वचः तव पित्रा समाज्ञप्तम् ममेदम् शृणु राघव भरताय प्रदातव्यमिदम् राज्यमकण्टकम् त्वया तु खलु वस्तव्यम् 9 वर्षाणि 5 च वने प्रव्रज काकुत्स्थपितरम् मोचयानृतात् तथेत्युवाच ताम् रामः कैकेयीमकुतो भयः चकार तद्वचः श्रुत्वा भर्ता मम दृढव्रतः दद्यान्न प्रतिगृह्णीयात् सत्यम् ब्रूयान्न चानृतम् एतद्ब्राह्मण रामस्य व्रतम् धृतमनुत्तमम् तस्य भ्राता तु वैमात्रो लक्ष्मणो नाम वीर्यवान् रामस्य पुरुषव्याघ्रः सहायः समरेरिह सभ्राता लक्ष्मणो राम ब्रह्मचारी दृढव्रतः अन्वगच्छद्धनुष्पाणिः प्रव्रजन्तम् मया सह जटीतापसरूपेण मया सह सहानुजः प्रविष्टो दण्डकारण्यम् धर्मनित्यो दृढव्रतः ते वयम् प्रच्युता राज्यात् कैकेय्यास्तु कृते 3 विचरामद्विजः श्रेष्ठवनम् गम्भीरमोजसा समाश्वसमुहूर्तम् तु शक्यम् वस्तुमिह त्वया आगमिष्यति मे भर्ता वन्यमादाय पुष्कलम् रुरून् गोधान् वराहांश्च हत्वा दायामि शम्भुः सत्त्वम् नाम च गोत्रम् च कुलमाचक्ष्व तत्त्वतः एकश्च दण्डकारण्ये किमर्थम् चरसि द्विज एवम् ब्रुवत्याम् सीतायाम् रामपत्न्याम् महाबलः प्रत्युवाचोत्तरम् तीव्रम् रावणो राक्षसाधिपः येन वित्रासिता लोकाः सदेवासुरमानुषाः अहम् स रावणो नाम सीते रक्षो गणेश्वरः त्वाम् तु काञ्चन वर्णाभाम् दृष्ट्वा कौशेयवासिनीम् रतिम् स्वकेषु दारेषु नाधिगच्छाम्यनिन्दिते बह्वीनामुत्तमस्त्रीणामाहृतानामितस्ततः सर्वासामेव भद्रम् ते ममाग्रमहिषी भव लङ्का नाम समुद्रस्य मध्ये मम महापुरी
सागरेण परिक्षिप्ता निविष्टा गिरिमूर्धनि तत्र सीते मया सार्धम् वनेषु विचरिष्यसि न चास्य वनवासस्य स्पृहयिष्यसि भामिनी पञ्चदास्यः सहस्राणि सर्वाभरणभूषिताः सीते परिचरिष्यन्ति भार्या भवसि मे यदि रावणेनैव मुक्ता तु कुपिता जनकात्मजा प्रत्युवाचानवद्याङ्गी तमनादृत्य राक्षसम् महागिरिमिवाकम्प्यम् महेन्द्रसदृशम् पतिम् महोदधिमिवाक्षोभ्यमहम् राममनुव्रता सर्वलक्षणसम्पन्नम् न्यग्रोधपरिमण्डलम् सत्यसन्धम् महाभागमहम् राममनुव्रता महाबाहुम् महोरस्कम् सिंहविक्रान्तगामिनम् नृसिंहम् सिंहसङ्काशमहम् राममनुव्रता पूर्णचन्द्राननम् रामम् राजवत्सम् जितेन्द्रियम् पृथुकीर्तिम् महाबाहुमहम् राममनुव्रता त्वम् पुनर्जम्बुकः सिंहीम् मामिहेच्छसि दुर्लभा नाहम् शक्या त्वया स्प्रष्टुमादित्यस्य प्रभा यथा पादपान् काञ्चनान् नूनम् बहून् पश्यसि मन्दभाग् राघवस्य प्रियाम् भार्याम् यस्त्वमिच्छसि राक्षस क्षुधितस्य च सिंहस्य मृगशत्रोस्तरस्विनः आशीविषस्य वदनाद्दंष्ट्रामादातुमिच्छसि मन्दरम् पर्वतश्रेष्ठम् पाणिना हर्तुमिच्छसि कालकूटम् विषम् पीत्वा स्वस्तिमान् गन्तुमिच्छसि अक्षिसूच्या प्रमृजसि जिह्वया लेढिचक्षुरम् राघवस्य प्रियाम् भार्यामधिगन्तुम् त्वमिच्छसि अवसज्य शिलाम् कण्ठे समुद्रम् तर्तुमिच्छसि सूर्याचन्द्रमसौ चोभौ पाणिभ्याम् हर्तुमिच्छसि यो रामस्य प्रियाम् भार्याम् प्रदर्शयितुमिच्छसि अग्निम् प्रज्वलितम् दृष्ट्वा वस्त्रेणाहर्तुमिच्छसि कल्याणवृत्ताम् यो भार्याम् रामस्याहर्तुमिच्छसि अयोमुखानाम् शूलानामग्रे चरितुमिच्छसि रामस्य सदृशीम् भार्याम् योऽधिगन्तुम् त्वमिच्छसि यदन्तरम् सिंहसृगालयोर्वने यदन्तरम् स्यन्दनिकासमुद्रयोः सुराग्र्यसौवीरकयोर्यदन्तरम् तदन्तरम् दाशरथेस्तवैव च यदन्तरम् काञ्चनसीसलोहयोर्यदन्तरम् चन्दनवारिपङ्कयोः यदन्तरम् हस्तिविडालयोर्वने तदन्तरम् दाशरथेस्तवैव च यदन्तरम् वायसवैनतेययोर्यदन्तरम् मद्गुमयोरयोरपि यदन्तरम् हंसकगृध्रयोर्वने तदन्तरम् दाशरथेस्तवैव च तस्मिन् सहस्राक्षसमप्रभावे रामे स्थिते कार्मुकबाणपाणौ हृतापितेऽहम् न जराङ्गमिष्ये आज्यम् यथामक्षिकयावकीर्णम् इतीव तद्वाक्यमदुष्टभावा सुदुष्टमुक्त्वा रजनीचरम् तम् गात्रप्रकम्पाद्यथिता बभूव वातोद्धता सा कदलीव तन्वी ताम् वेपमानामुपलक्ष्य सीताम् स रावणो मृत्युसमप्रभावः कुलम् बलम् नाम च कर्म चात्मनः समाजचक्षे भयकारणार्थम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 47 सर्गः।